श्री गरुडकवचम्। अस्य श्री गरुडकवच स्तोत्रमन्त्रस्य नारद ऋषिः वैनतेयो देवता अनुष्टुप् छन्दः मम गरुडप्रसाद सिद्ध्यर्थे जपे विनियोगः। शिरो मे गरुडः पातु ललाटं विनतासुतः नेत्रे तु सर्पः पातु कर्णौ पातु सुरार्चितः नासिकां पातु सर्पारिः वदनं विष्णुवाहनः सूर्यसूतानुजः कण्ठं भुजौ पातु महाबलः हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः नखान्नखायुधः पातु कक्षौ मुक्तिफलप्रदः स्तनौ मे विहगः पातु हृदयं पातु सर्पः नाभिं पातु महातेजाः कटिं पातु सुधाहरः ऊरु पातु महावीरः जानुनी चण्डविक्रमः जङ्घे दण्डायुधः पातु गुल्फौ विष्णुरथः सदा सुवर्णः पातु मे पादौ तार्क्ष्याः पादाङ्गुली तथा रोमकूपानि मे वीरः त्वचं पातु भयापः। इत्येवं दिव्यकवचं पापघ्नं सर्वकामदं यः पठेत् प्रातरुत्थाय विषदोषं प्रणश्यति। त्रिसन्ध्यं यः पठेन्नित्यं बन्धनात् मुच्यते नरः। द्वादशाहं पठेद्यस्तु मुच्यते शत्रुबन्धनात्। एकवारं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः। वज्रपञ्जरनामेदं कवचं बन्धमोचनम्। इति श्रीनारद गरुड संवादे गरुडकवचम्।